नमः सर्वेभ्यः। वर्गे स्वागतम्। विषयः अस्ति गतिसमासः इति विषयः। तत्र कुगतिप्रादयः इति सूत्रेण गतिसमासस्य विधानं भवति। गतिसंज्ञकः कृदन्तेन प्रातिपदिकेन सह समस्यते। तर्हि गतवर्गे उदाहरणानि दत्तानि, ततः अग्रे गच्छामः। किं वंशी भगिनी पठति वा? एतेषु उदाहरणेषु आं भगिनि। अतः एतेषु उदाहरणेषु प्रादीनां साक्षात् उपसर्गसंज्ञा भवति इति कृत्वा तेषां साक्षात् गतिसंज्ञा अपि जायते। एतेभ्यः गतिसंज्ञकेभ्यः उत्तरे यत् कृदन्तप्रातिपदिकमस्ति तेन सह प्रातिपदिकावस्थायाम् एव गतिसमासः जायते। उत्तरपदस्य पदसंज्ञा न जाता एतावता प्रातिपदिक अवयव अवस्थायाम् एव अस्ति। यथा प्रायोगः कृयोगः त्वा, प्रायोगः कृयोगः नुव्, प्रायोगः सिच् योगः नुव्, सुयोगः वच् योगः तिन्। एतेषु यः प्रादिः अस्ति तस्य क्रियया सह साक्षात् योगः अस्ति। अनयोः मध्ये अन्या क्रिया नास्ति इति कृत्वा अत्र या क्रिया अस्ति तया क्रियया सह एव प्रादेः उपसर्गसंज्ञा गतिसंज्ञा च अस्ति। तत्र अस्माभिः यानि उदाहरणानि दृष्टानि, तत्र उदाहरणेषु प्रादीनां साक्षात् उपसर्गसंज्ञा भवति इति तु ज्ञायते एव। तस्मात् प्रादीनां गतिसंज्ञा अपि भवति इति अपि ज्ञायते, यतोहि तत्र गतिश्च इति सूत्रेण गतिसंज्ञा अपि भवति, प्रादीनां तत्र उपसर्गसंज्ञा अपि भवति। एतेभ्यः गतिसंज्ञा उत्तरे यत् तत्र तु किम् उक्तम् इत्युक्ते गतिसंज्ञा यदा जायते तस्मात् प्रातिपदिक अवस्थायामेव तस्य समासः गतिसमासः भवति इति तु अस्माभिः पठितं। यतोहि तत्र संज्ञा यत् अस्ति तत् सुबन्तेन सह न भवति, परन्तु कृदन्तप्रातिपदिकेन सह तत् समासः भवति इति अपि दृष्टम्। उदाहरणेषु तत्र प्रायोगः कृयोगः त्वा इति अस्ति, तत्र प्रा इति उपसर्गसंज्ञा अपि अस्ति, गतिसंज्ञा अपि प्राप्नोति। यदा तत्र कृदन्तप्रातिपदिकेन तत्र समासः जातः इति मत्वा तत्र प्रायोगः कृ इत्यनेन तत्र प्रथमं समासः भवति, तस्मात् द्वायोगः भवति। अतः तत्र गतिसमासः भवति इति अपि ज्ञायते। एतेषु उदाहरणेषु प्रायोगः त्वा, प्रायोगः कृयोगः नुवुल् इति एते उदाहरणेषु तत्र अस्माभिः ज्ञायते एव। अपि च यत् एतेषु तस्य क्रियया सह, तत्र तु कृ इति क्रिया अस्ति, क्रियया सह तत्र साक्षात् योगः भवति। अतः तत्र मध्ये किमपि अन्या क्रिया न आगच्छति इति कारणात् तत्र गतिसमासः प्रादीनां साक्षात् क्रियया सह भवति इति बुध्यते भगिनि। तत्र समीचीनम्। इत्युक्ते तत्र प्रयोगः कृ इत्यत्र साक्षात् योगः अस्ति, मध्ये अन्या क्रिया नास्ति। यथा अत्र प्रगतः नायकः इत्यत्र प्रयोगः गतः योगः नि इति अस्ति, तत्र तु प्र इत्यस्य योगः गम् धातुना सह अस्ति, न तु नि धातुना सह। अतः प्र इत्यस्य गतिसंज्ञा नि धातुना सह नास्ति इति कृत्वा तत्र गतिसमासः इति वक्तुं न शक्यते। नमस्कारः भगिनि। इदानीं मम सन्देहः अस्ति। इदानीं प्रायोगकृयोगत्वा इति अस्ति, यदि केवलं कृयोगत्वा इति स्थिते तत्र समासः अस्ति वा न वा भगिनि? एवं कृयोगत्वा एव अस्ति। कृयोगः इत्यत्र समासः नास्ति, सूत्रं नास्ति, तथा नास्ति। अस्तु, कृदन्तं पदम् अस्ति, केवलं कृदन्तमेव अस्ति। अस्तु, प्रायोगः कृयोगः त्वा इत्यत्र समासः अस्ति। तर्हि
प्रादीनामेव तत्र समासः भवति अत्र सन्देहः भवति यथा प्रादिसमासः वा गतिसमासः वा इति एव खलु तर्हि अत्र गतिसमासः एव यतोहि मध्ये अन्यत् क्रिया नास्ति इति एव आशयः सम्यक् न श्रूयते सम्यक् श्रोतुं शक्नुवन्ति मध्ये मध्ये भग्नः जायते भग्नः जायते वा तर्हि अहं बहिः गत्वा पश्यामि किमस्ति इति तत्र प्रायः श्रूयते वा इदानीं श्रूयते एव मया बहिः ओके अहं बहिः गच्छामि गृहे सिग्नल् नास्ति ओ एवं वा ओके तर्हि आम् तर्हि प्र इत्यस्य इदानीं कृत्वा योगः अस्ति इति कृत्वा गतिसंज्ञा उपसर्गसंज्ञा च जायते अतः गतिसमासः प्रयोगः कृयोगः त्वा इत्यत्र प्रादिसमासः किमर्थं नास्ति इति कोऽपि वदति वा अत्र प्रायः सुबन्धं नास्ति खलु तदेव सुबन्धं नास्ति किं सुबन्धं प्राचार्यः इति आचार्यशब्दः सुबन्तम् अस्ति प्रगतः इति मध्ये कृदन्तम् अस्ति तत्र क्रिया प्रा इत्यस्य क्रियायोगः प्रगत गम् धातोः एव अस्ति न तु आचार्यशब्देन अन्वयः नास्ति इति वा अत्र अस्तु मध्यमपदलोपी इति अपि अन्यसमासः अस्ति खलु तस्य अपि च अस्य कः भेदः मध्यमपदलोपी समासः कर्मधारयसमासः अस्ति खलु न केवलं पृच्छामि यतोहि तत्रापि कश्चन लोपः भवति पदस्य लोपः भवति अत्रापि लोपवत्येव अस्ति खलु तत्र विशेषणविशेषभावः अस्ति अत्र विशेषणविशेषभावः नास्ति खलु ओ एवं तत्र विशेषणविशेषभावः अस्ति तत्र कर्मधारयसमासे वयं पश्यामः तद् दृष्ट्वा अत्र अनेन सह कः भेदः इति चिन्तयितुं शक्नुमः परन्तु सामान्यतया मध्यमपदलोपि इत्यत्र तु कर्मधारयसमासः अस्ति यथा किमस्ति तत्र उदाहरणं शाकपार्थिवः शाकप्रियः पार्थिवः तर्हि शाकस्य प्रियः खलु शाकः प्रियः यस्य सः शाकप्रियः पार्थिवः इति तत्र शाकप्रियः इति बहुव्रीहिसमासः शाकः प्रियः यस्य सः पार्थिवः शाकप्रियः पार्थिवः प्रियः इत्यत्र लोपः शाकप्रियः इति विशेषणमस्ति पार्थिवः इत्यस्य ओ एवं शाकपार्थिवः इति भवति अस्तु अस्तु केवलं भेदम् अवगन्तुं पृष्टवान् धन्यवादः तत्र विशेषभावः अस्ति अत्र तादृशम् अस्तु तत्र तु प्रादेः व्यवहारः नास्ति खलु कर्मधारयसमासे अत्र तु प्रादीनां व्यवहारः अस्ति इत्युक्ते एतावता यत् प्रादीनां व्यवहारः इत्यपि एकः अस्तु तर्हि इदानीम् अत्र किम् अस्माकम् अनिमा भगिनी प्रतिपादयतु अस्मिन् चित्रे किम् अस्ति इति आं भगिनि तत्र प्रादियुक्तं पदम् अस्ति चेत् तत्र प्रथमतः वयं पश्यामः तत्र णत्वम् अथवा षत्वम् उपसर्गसंज्ञाम् आधारीकृत्य अस्ति वा इति यथा सुषिक्तम् अथवा सुष्टुतम् इति तादृशम् अथवा प्रणायकः इति उपसर्गसंज्ञाम् आधारीकृत्य णत्वम् अथवा षत्वम् अस्ति चेत् वयं झटिति ज्ञातुं शक्नुमः गतिसमासः एव यतोहि तादृशानि सूत्राणि सन्ति उपसर्गसंज्ञाम् आधारीकृत्य षत्वं भवति अथवा णत्वं भवति इति तादृशम् अस्ति अतः वयं ज्ञातुं शक्नुमः इति तादृशं णत्वं षत्वं नास्ति चेत् तर्हि वयं
प्रवचनीयसंज्ञाविधायकसूत्रस्य प्रवृत्तिः तत्र भवति वा इति प्रथमं पश्यामः। तत्र कर्मप्रवचनीयसंज्ञा एव नास्ति चेत् तर्हि उपपदसंज्ञाविधायकविशिष्टं सूत्रमस्ति वा इति पश्यामः। तत् अस्ति चेत् उपपदसमासः एव इति ज्ञातुं शक्नुमः। यदि कर्मप्रवचनीयसंज्ञा अस्ति तर्हि तत्र तु अव्ययीभावसमासः अपि अग्रे गत्वा भवितुम् अर्हति। तदस्ति चेत् अव्ययीभावसमासः एव भवति। नो चेत् वयं प्रादिसमासः तत्र भवितुम् अर्हति वा इति अपि पश्यामः। यदि उपपदसंज्ञा अपि नास्ति कर्मप्रवचनीयसंज्ञा अपि नास्ति चेत् तदपि प्रादिसमासं भवितुम् अर्हति। अतः तदपि एकवारं दृष्ट्वा एव गतिसमासं प्रति वयं गच्छामः। यतोहि प्रादेः सु अति इति तादृशं अस्ति चेत् कर्मप्रवचनीयसंज्ञा अस्ति चेत् तदापि भवितुम् अर्हति। अन्य ये प्रादयः सन्ति आङ् ईषदर्थे दुर् इति निन्दार्थे तादृशम् अस्ति चेदपि वयं पश्यामः तद् भवति वा इति प्रादिसमासः अस्ति वा इति वयं पश्यामः। तादृशं भवति चेत् न भवति चेदेव गतिसमासं प्रति वयं गच्छामः। सो प्रथमं उपपदसमासः प्रादिसमासः अव्ययीभावसमासः एतत् सर्वं न भवति चेत् तर्हि गतिसमासः भवितुम् अर्हति इति ज्ञातुं शक्नुमः। आं सम्यक् भगिनि। तर्हि आदौ सामान्यचिन्तनं किमस्ति इति चेत् णत्वं षत्वम् अस्ति वा, प्रादिः अस्ति न णत्वं षत्वम् अस्ति वा इति पश्यामः चेत् णत्वं षत्वम् अस्ति चेत् साक्षात् वयं ज्ञातुं शक्नुमः संज्ञाम् आधारीकृत्य णत्वं षत्वं। तर्हि उपसर्गसंज्ञाम् आधारीकृत्य णत्वं षत्वं चेत् तत्र केवलं गतिसमासः एव भवितुम् अर्हति। तत्र उपसर्गसंज्ञा अस्ति चेत् गतिसंज्ञा अपि भवति। अतः णत्वं षत्वं वर्तते चेत् गतिसंज्ञा उपसर्गसंज्ञाम् आधारीकृत्य वर्तते इति कृत्वा तत्र गतिसमासः भवति। इदानीं णत्वं षत्वं किमपि न दृश्यते। तादृशप्रसङ्गेषु क्रमेण चिन्तनीयं भवति। प्रथमतया अत्र प्रादेः धातुना योगः अस्ति वा इति चिन्तनीयम्। धातुना योगः अस्ति, अनन्तरं प्रादेः कर्मप्रवचनीयसंज्ञा अस्ति वा, विधायकसूत्रं किमपि अस्ति वा। यतोहि कतिचन सूत्राणि एव सन्ति कर्मप्रवचनीयसंज्ञां विदधातुं। तर्हि कर्मप्रवचनीयसंज्ञा अस्ति चेत् तदानीं तत्र आङ् इति अस्ति चेत् तत्र आङ् मर्यादा अभिविद्योः इत्यनेन अव्ययीभावसः भवितुम् अर्हति। आङ् इति मर्यादावचने मर्यादार्थे अभिविद्यार्थे आङ् इति उपसर्गस्य अव्ययस्य कर्मप्रवचनीयसंज्ञा भवति धातुना योगे। तदानीं तत्र अव्ययीभावसमासः भवितुमर्हति। इदानीम् आङ् विहाय अन्य कर्मप्रवचनीयसंज्ञा वर्तते चेत् तत्र तदर्थम् अव्ययीभावसमासं विदधातुं तत्र सूत्रं किमपि नास्ति, केवलम् आङ् इत्यस्य विषये अस्ति। अन्यकर्मप्रवचनीयसंज्ञा अस्ति चेत् तदानीम् अव्ययीभावसमासस्य प्रसङ्गे अन्यानि सूत्राणि सन्ति, आङ् विहाय अन्यानि सूत्राणि सन्ति। तत् अनुगुणम् अव्ययीभावसमासः भवति वा इति चिन्तनीयम्। अव्ययीभावसमासः भवति चेत् तर्हि तत्र अव्ययीभावसमासः। इदानीं तत्र अव्ययीभावसमासं कर्तुं सूत्रं किमपि नास्ति इति चिन्तयतु। तदनन्तरं चिन्तयामः इदानीं प्रादिः अस्ति, कर्मप्रवचनीयसंज्ञा कः अस्ति वा नास्ति वा, तत्र संज्ञाविधायकसूत्रं किमपि अस्ति वा इति चिन्तनीयम्। उपसंज्ञाविधायकसूत्रं किमपि अस्ति चेत् साक्षात् उपपदसमासः भवति। तर्हि इदानीं पुनः इदानीम् अत्र प्रादिः अस्ति, उपपदसंज्ञां कर्तुं सूत्रं नास्ति। तर्हि प्रादिः सु अति आङ् इति ईषदर्थे दुर् इति अस्ति चेत् तत्र साक्षात्
सुबन्तेन सह समासः प्रादिसमासः एव भवति। एतत् सर्वं किमपि नास्ति प्रादे धातुः तत्र वर्तते, तत्र तु कतिसमासः एव भवति। कति संज्ञा भवति, उपसर्गसंज्ञा भवति, कति समासः भवति। अतः अत्र किञ्चित् विचारणीयं कीदृशसमासः भवितुमर्हति इति विचार्य अन्ततो गत्वा समासः इति वक्तुं शक्नुमः। सम्पूर्णतया एवमेव भवति इति न, इट्स् जस्ट् लैक् अ गैड्लैन्, एवं चिन्तयितुं शक्नुमः इति। प्रायेण एवं भवति, कुत्रचित् अपवादः अस्ति वा इत्यपि विचारणीयं, परन्तु सम्यक् मानचित्रं वर्तते। श्रूयते किम्? आम् आम् श्रूयते भगिनि। तत्र भगिनी तत्र अन्ते यत् एरो दत्तं किल, तत्र ब्लू एरो, तत् आवश्यकं वा? यतोहि तत्र गतिसंज्ञा अभवत् किल, गतिसंज्ञायाः किं दर्शनं तु अभवत् किल, तत्र पुनः तत्र किमर्थं तत्र दत्तं? गतिसंज्ञाया दर्शनं कुत्र गतं, कुत्र जातं? न, यत्र कर्मप्रवचनीयसंज्ञा अस्ति, न यत्र कर्मप्रवचनीयसंज्ञा अस्ति, यतः तु अस्ति, कर्मप्रवचनीयसंज्ञा अपि अस्ति, सामान्यतया प्रादिसमासः न भवति, परन्तु सु अति इत्यनयोः प्रादिसमासः भवति। परन्तु इदानीं प्रादेः सुबन्तेन सह योगः सुबन्तेन सह योगः नास्ति। यदि प्रादेः सु अति आङ् दुर् इत्यस्य सुबन्तेन सह योगः नास्ति, तदानीं गतिसंज्ञायाः चिन्तनं। यदि प्रादेः सुबन्तेन योगः अस्ति, तदानीं प्रादिसमासस्य चिन्तनं। स्पष्टमस्ति भगिनि। अनिमा भगिनी धन्यवादः, बहु सम्यक् कृतवती। आं भगिनि, मम कृते अपि बहु उपयोगाय अस्ति। धन्यवादः। किमपि न श्रूयते। श्रूयते वा? किं मम पार्श्वे न श्रूयते वा? इदानीमेव न श्रूयते भगिनि। श्रोतुं शक्नुवन्ति वा? न भगिनि, न श्रूयते वा? किमपि न श्रूयते। इदानीं श्रूयते भगिनि, न श्रूयते। इदानीं श्रूयते। किमर्थं किं न किञ्चित् कालात् पूर्वं किं जातम् इति चेत्, मम अन्म्यूट् बटन् इदानीं तत् FCC मध्ये क्लेशः अस्ति, अन्म्यूट् न जायते इति कृत्वा यदा अहम् अन्म्यूट् करोमि तदानीं म्यूट् मध्ये जायते इति कृत्वा मध्ये न श्रुतम्। तदा भवति चेत् यदि इण्टर्नेट् स्पीड् नास्ति तदा एव भवति। इदानीं अहं न जानामि, अत्र नेट्वर्क् सम्यक् नास्ति। अहं बहिः एव अस्मि, परन्तु तथापि नेट्वर्क् सम्यक् नास्ति। अस्तु, तर्हि अग्रे गच्छामः। किमपि न श्रूयते, बहु क्लेशः अस्ति, तर्हि अग्रे गन्तुं न शक्नुमः, परन्तु अवगन्तुं शक्यते इति वदति चेत् अग्रे गच्छामः। अग्रे गन्तुम् अर्हामः इति मन्ये भगिनि। मध्ये मध्ये एव कदाचित् भवति, नो चेत् श्रोतुं शक्नुमः। अस्तु, तर्हि अत्र किं सरला भगिनी अग्रे पठति वा? नमस्कारः भगिनी।
उपसर्गसंज्ञा कारभगिनी उपसर्गसंज्ञा गतिसंज्ञा निपातसंज्ञा त्रयाणामपि सहवासः आकारात् एका संज्ञा प्रथमाध्यायस्य चतुर्थपादे प्रथमसूत्रम् इत्यस्मात् सूत्रात् आरभ्य कराडा कर्मधारे द्वितीयाध्याये द्वितीयपादे अष्टत्रिंशत् सूत्रं पर्यन्तम् एकस्य रूपस्य एका एव संज्ञा अर्हा तत्र सर्वत्र परस्य संज्ञासूत्रस्य बलं विप्रतिषेधे परं कार्यं प्रथमाध्यायस्य चतुर्थपादे द्वितीयसूत्रम् इत्यनेन अथवा अपवादभूतत्वात् आकारारा संज्ञा इति सूत्रम् अस्ति अनेन वयम् एका एव संज्ञा स्वीकर्तुं शक्नुमः तस्य यत् अधिकारः अस्ति प्रथम अध्यायस्य चतुर्थपादे प्रथमसूत्रात् आरभ्य द्वितीय अध्याये द्वितीयपादे अष्टत्रिंशत् सूत्रपर्यन्तं किन्तु यदि एका अधिका संज्ञा आगच्छति तत्र का संज्ञा स्वीकर्तव्यम् इति भवति विप्रतिषेधे परं कार्यम् अनेन सूत्रेण या परा संज्ञा अस्ति तत् स्वीकर्तव्यं विप्रतिषेधे परं कार्यम् इत्यस्य सूत्रम् अस्ति साक्षात् एक आकारात् एका संज्ञा तस्य अनन्तरम् अस्ति प्रादिगणे ये शब्दाः सन्ति तेषाम् अद्रव्यवाचिषु अर्थेषु निपातसंज्ञा भवति प्रादयः इति अस्ति 58 इति सूत्रेण उपसर्गक्रियायोगे 1459 गतिश्च 1460 इति द्वाभ्यां सूत्राभ्यां तेषां शब्दानां क्रियायोगे उपसर्गसंज्ञा गतिसंज्ञा च भवति आहत्य एतेषां प्रादीनां तिस्रसंज्ञा भवितुम् अर्हन्ति एताः सर्वाः संज्ञाः आकारात् एका संज्ञा इति क्षेत्रे सन्ति तर्हि कथम् एतासां सर्वासां संज्ञानाम् एकत्र सहवासः सम्भवति इदानीं दत्तमस्ति प्रादिगणे ये शब्दाः वयं जानीमः प्रादि अस्ति इति अद्रव्यवाचिषु भवति तेषां निपातसंज्ञा भवति प्रादय इति सूत्रेण तत्र यदि निपातसंज्ञा आगच्छति तदनन्तरं यत् उपसर्गक्रियायोगे अनेन धातुतः यदि प्रादि दीयते तस्य उपसर्गसंज्ञा भवति तस्य अपि यत् सूत्रक्रमः अस्ति 1459 प्रादय तस्य सूत्रकमस्ति 1458 तदनन्तरं गतिश्च वयं दृष्टवन्तः यदि उपसर्गक्रियायोगे अस्ति तस्यापि गति संज्ञा भवति इदानीं कथं त्रयाणां यत् प्रादि उपसर्ग गति इति संज्ञा तेषां सहवासः कथं भवति इति यदि आकारारा एका संज्ञा अस्मिन् क्षेत्रे यदि आगच्छति तो तस्य उत्तरम् अधोभागे अस्ति किन्तु यदि वयं जानीमः यत्र गतिश्च यत्र अस्ति तत्र चकारग्रहणेन उपसर्गसंज्ञा पूर्वसूत्रात् आगच्छति तो तत्र गतिश्च उपसर्गसंज्ञा द्वयोः भवति प्रादि यत्र अस्ति प्रादि इति उत्सर्गसूत्रम् अस्ति प्रादि इति तो प्रादि एव अद्रव्यवाचिषु अस्ति इत्यस्य संज्ञा अपि भवति तो एतेषां सहवासः भवितुं शक्नोति इति अस्ति कथं प्रादि निपातसंज्ञा अपि च उपसर्गसंज्ञा एकत्र समावेशः यतोहि उपसर्गसंज्ञा परसूत्रात् वयं स्वीकुर्मः विप्रतिषेधे परकार्यम् अनेन किन्तु प्रादि तिष्ठति अधोभागे पठामि भगिनि कथं सम्भवति इति एतावत् न चिन्तयति खलु
किं प्रागेश्वरन् निपातः इत्यनेन किम् निपातसंज्ञा अपि भवति इति प्रादयः कृते प्रादय एव उपसर्गः भवन्ति न भगिनि? प्रादयः एव उपसर्गः भवन्ति परन्तु प्रादयः इत्यस्य या निपातसंज्ञा इत्युक्ते एकस्यैव तिस्रः संज्ञाः भवितुमर्हन्ति वा इति प्रश्नः आम् इति वयं दृष्टवन्तः इत्युक्ते उपसर्गसंज्ञा गतिसंज्ञा तु धातुना योगे भवति खलु आम् निपातसंज्ञा कदा भवति स्वरादिनिपात्य इति अनेन भवति न सूत्रेण अनेन अव्ययं भवति स्वरादि न स्वरादिनिपातं संज्ञा भवति तत्तु भिन्नम् इदानीं तत्र निपातसंज्ञा प्रादयः इत्यनेन सूत्रेण एव भवति निपातः प्रागेश्वरः निपातः तत्र सूत्राणि सन्ति यैः निपातसंज्ञा भवति तर्हि प्रश्नः अस्ति एकस्य निपातसंज्ञा उपसर्गसंज्ञा गतिसंज्ञा तिस्रः अपि संज्ञाः भवन्ति वा गतिश्चनेन च यति अस्ति चकार स्वीकृत्य अनेन अनेकसंज्ञानां समावेशः सम्भवति इति वयम् अधीतवन्तः भवति न अपि उपसर्गसंज्ञा एकत्र संज्ञा निपातसंज्ञा भगिनी न भङ्गं भवति ध्वनि प्रश्नः न अवगतः भगिनी न श्रूयते मध्ये मध्ये भङ्गं भवति न न इदानीं नो चेत् श्रूयते भगिनी इदानीं न श्रूयते स्क्रीन् शेरिङ्ग् स्थगयतु भगिनी सामान्यरीत्या वदतु वयं करपत्रं पश्यामः यदि भवत्याः लिङ्क् मध्ये क्लेशः अस्ति तत्र इदानीं श्रूयते किम् अधुना श्रूयते आं भगिनि श्रूयते खलु सम्यक् तर्हि इदानीं प्रश्नः इत्युक्ते दृष्ट्वा एवं भाति यत् तिस्रः अपि संज्ञाः एकत्र भवन्ति इति भाति तर्हि इदानीं प्रागीश्वरान् निपातः इत्यस्मात् निपातसंज्ञा भवति चादयो सत्त्वे प्रादयः इत्यादयः तत्र सूत्राणि त्रीणि सूत्राणि तर्हि तत्र असत्त्वे प्रागीश्वरान् निपातः इति अधिकारसूत्रमस्ति ततः अग्रे चादयो सत्त्वे तत्र चादिगणे निर्दिष्टाः शब्दाः अद्रव्यवाचिषु अर्थेषु निपातसंज्ञकाः भवन्ति खलु अद्रव्यवाची अर्थः इत्युक्ते द्रव्यम् इति तत्र कश्चन पदार्थः अस्ति लोके यत्र यस्य लिङ्गम् अस्ति संख्या अस्ति लिङ्गं संख्या यत्र भवितुमर्हति तस्य द्रव्यम् इति संज्ञा अस्ति तर्हि अद्रव्यवाची इत्युक्ते यस्य लिङ्गं संख्या नास्ति तर्हि निपातसंज्ञा यत्र लिङ्गं संख्या नास्ति तत्र एव निपातसंज्ञा भवति इत्युक्ते तत्र किञ्चित् अव्ययं भवितुमर्हति यत्र
लिङ्गं संख्या नास्ति तत्र तदपि इत्युक्ते अत्र उदाहरणार्थं पशुः इति शब्दः वर्तते पशु इति शब्दः वर्तते तत्र अर्थद्वयं वर्तते पशुशब्दस्य पशु इत्युक्ते सम्यक् इति एकः अर्थः जन्तुः इति अन्यः अर्थः अस्ति पशुः इति तत्र पशुः इति वयं वदामः चेत् तत्र लिङ्गसंख्या अन्वयः अस्ति परन्तु पशु इति वयं वदामः चेत् तत्र सम्यक् इति अर्थः पशु इत्युक्ते तत्र अव्ययमस्ति तर्हि इदानीं पशुशब्दः यत्र लिङ्गसंख्या अन्वयः नास्ति तादृशशब्दः तस्य निपातसंज्ञा भवति पशुशब्दस्य निपातसंज्ञा परन्तु पशुः इति वयं वदामः चेत् तत्र पुल्लिङ्गे अस्ति एकवचने अस्ति अतः पशुः इति शब्दस्य निपातसंज्ञा नास्ति तर्हि इदानीं यत्र उपसर्गसंज्ञा गतिसंज्ञा भवति तत्र धातुना योगः वर्तते धातुना योगः अस्ति चेत् तत्र लिङ्गान्वयः नास्ति परन्तु संख्यान्वयः अस्ति खलु यत्र धातुना सह योगः अस्ति यदा तत्र प्रकृत्वा इति न प्रकृत्य तदपि अव्ययमस्ति तत्रापि लिङ्गसंख्यान्वयः नास्ति यथा प्रकृत्वा इति वयं वदामः अथवा प्रकृत्य इति वदामः प्रकृत्य इति ल्यबन्तम् अव्ययसंज्ञकम् अस्ति खलु तत्र लिङ्गान्वयः नास्ति अन्वयः नास्ति अतः प्र इत्यस्य उपसर्गसंज्ञा अस्ति गतिसंज्ञा अस्ति निपातसंज्ञा तत्र भवितुमर्हति वा न वा किं चिन्तनम् अर्हति कथम् अर्हति कारणे कि प्र इति प्रादि अस्ति य इति त्वा इत्यस्य न आगच्छति तु त्वा इत्यस्य अव्ययसंज्ञा अस्ति कारण कि तत् सूत्रम् अस्ति त्वा तोसुन् कस्ुन् अनेन तो स्थानिवत् भावेन अत्र अव्ययसंज्ञा भवति तेन किम् तेन किं तत्र प्रश्न न अवगतम् न प्रकृत्य इत्यत्र अव्ययसंज्ञा भवति इत्यनेन तत्र निपातसंज्ञा भवति वा उपसर्गसंज्ञा भवति वा गतिसंज्ञा भवति वा तत्र तस्मिन् विषये वदतु उपसर्गसंज्ञा तु अस्ति कारण उपसर्गसंज्ञा अस्ति तदा एव प्रकृत्य इति पदं निष्पन्नम् अभवत् अपि निपातसंज्ञा अस्ति वा न वक्तुं शक्नोमि इत्युक्ते त्रयाणां तिसॄणामपि संज्ञानां समावेशः एकत्र भवति वा इति एव प्रश्नः खलु आमाम् इत्युक्ते उदाहरणमस्ति वा यत्र तिस्रः अपि संज्ञाः भवन्ति इदानीम् अहं केवलम् उच्चैः चिन्तयन्ती अस्मि इदानीम् एकम् उदाहरणमस्ति अवदत्
अवदत्त इति एकम् उदाहरणम्। अव इत्यस्य इति प्रादेः क्रियायोगे उपसर्गसंज्ञा गतिसंज्ञा च भवितुम् अर्हति, परन्तु तस्य तादृश अव इत्यस्य यत्र उपसर्गसंज्ञा नास्ति तत्र एकेन गणसूत्रेण निपातसंज्ञा भवितुम् अर्हति। यथा अवदत् इति अहं वदामि, तत्र अवदत्त इत्यत्र अव इति वस्तुतः प्रतिरूपकम् अस्ति। प्रतिरूपकम् अव इति साक्षात् उपसर्गः नास्ति, अव इति तत्र रूपं दृश्यते, परन्तु वस्तुतः अव इति अव्ययं नास्ति, परन्तु निपातसंज्ञकः वर्तते। अतः मम भाति यत् तिस्रः अपि संज्ञाः एकत्र न भवन्ति। यत्र निपातसंज्ञा अस्ति तत्र उपसर्गसंज्ञा गतिसंज्ञा च न भवति। यत्र धातुना सह योगः भवति प्रादेः, तत्र प्रादेः निपातसंज्ञा न भवति, यतोहि धातोः योगः यदा अस्ति तत्र तु वचनं तु आयाति खलु, संख्यान्वयः तु आयाति। यत्र लिङ्गान्वयः संख्यान्वयः नास्ति तत्र किं निपातसंज्ञा भवति, परन्तु यत्र धातुः आयाति तत्र तु संख्यान्वयः भवति खलु। अतः मम भाति यत् यत्र उपसर्गसंज्ञा गतिसंज्ञा च भवति तत्र तु निपातसंज्ञा न भवति एव। अतः यद्यपि निपातसंज्ञा अपि आकडारात् एका संज्ञा इति क्षेत्रे अस्ति, तथापि एकत्र उपसर्गसंज्ञा गतिसंज्ञा निपातसंज्ञा च न भवति इति मम भाति प्रादेः प्रसङ्गे। परन्तु तत्र अन्यत्र ऊर्यादिषु दाचश्च इत्यत्र तत्र वयं पश्यामः चेत् तत्र तु गतिसंज्ञा उपसर्गसंज्ञा निपातसंज्ञा अपि भवितुम् अर्हति। तत्र तत् कथम् इति अग्रे पश्यामः। परन्तु इदानीं प्रादेः विषये तु गतिसंज्ञा उपसर्गसंज्ञा निपातसंज्ञा एकत्र न भवति। भगिनी, प्रकृत्य यद् भवती प्रश्न पृष्टवती, तत्र निपातसंज्ञा नास्ति, केवलम् उपसर्गसंज्ञा अस्ति, अपि गतिसंज्ञा अस्ति इति अस्ति। अस्तु। अत्र अस्मिन् विषये किञ्चित् इतोपि चिन्तनीयं भवति। निपातसंज्ञायाः प्रयोजनं किम् अस्ति? निपात एकाच् अनाङ् अस्ति खलु सूत्रम्। एकः एव सूत्रमस्ति किल तत्र? न, एकमेव सूत्रमिति न, अव्ययमपि भवति स्वरादिनिपातनेन। निपातम् अव्ययम् अस्तु, परन्तु प्रयोजनम् अन्यत् प्रयोजनं किमपि अस्ति वा इति पश्यन्ति। यतोहि प्रादेः तु अवश्यं निपाताः भवन्ति, तस्मात् अनन्तरं निपातसंज्ञा कर्तुम् आवश्यकता का इत्येव मम मनसि आगतम्। किं वदति? प्रादयः इति सूत्रे निपातसंज्ञा भवति किल, तस्मात् निपातसंज्ञा तत्र एकस्मिन् सूत्रे एव तस्य प्रयोजनम् अस्ति। तत्र बहूनि सूत्राणि सन्ति भगिनी। निपात एकाच् अनाङ्, स्वरादिनिपातम् अव्ययम्, यावत् लट् निपातस्य च इति बहूनि सूत्राणि सन्ति। तत्तु एका जनाङ् इति तु तत्र भिन्नमस्ति। एकः एव अच् भवेत्, तत्र तु भिन्ना वर्तते। परन्तु प्रादयः ये निपाताः भवन्ति तेषाम् उपयोगः प्रादयः निपातः न भवन्ति इत्येव मया इदानीम् उक्तं खलु। एवं वा? परन्तु प्रादयः इति सूत्रे तु निपातसंज्ञा अपि भवति न। प्रादीनां निपातसंज्ञा अद्रव्यवाचिषु अर्थेषु,
हा सत्यं, तत्र अद्रव्यवाचशब्देषु एव भवति सत्यं। चादयोः सत्त्वे अपि अस्ति किल, च आदिसत्त्वे निपातसंज्ञा प्राप्नुवन्ति, सत्यं। च इति तु तत्र तु अव्ययरूपेण अस्ति खलु च इति। सत्यं। निपातसंज्ञायाः प्रयोजनं स्पष्टता नास्ति भगिनि। अस्तु पश्यामः अग्रिम एकवारं दृष्ट्वा तद् कक्षायां पश्यामः। न निपातसंज्ञकानां प्रगृह्यसंज्ञा भवति। निपातसंज्ञा नास्ति चेत् प्रगृह्यसंज्ञा न भवति। एकाच् संज्ञकः अस्ति चेत् प्रगृह्यसंज्ञा भवति। प्रगृह्यसंज्ञा अस्ति चेत् अन्यत् किमपि भवति। यथा ईदुदेत् द्विवचनं प्रगृह्यम् इत्यादीनि सन्ति खलु। आम् सत्यं भगिनि। अस्तु संज्ञायाः प्रयोजनं किम् इति चेत् निपातसंज्ञा भवति, तदनन्तरं प्रगृह्यसंज्ञा भवति। प्रगृह्यसंज्ञा भवति चेत् सन्धिः न भवति, प्रकृतिभावः भवति, एवमस्ति खलु। अस्तु अस्तु। परन्तु भवती वदति तत्र यदि तत्र आकलनात् एका संज्ञा इत्यस्मिन् अधिकारे सन्ति इति कारणात् प्रादयः अद्रव्यवाचे अर्थेषु एव निपातसंज्ञा प्राप्नोति। अत्र तु संख्या अवगम्यते इति कारणात् तत्र निपातसंज्ञा न तिष्ठति इत्येव भवती वदति किल। कुत्र संख्या अवगम्यते? प्राकृत्य इति वदामः, क्रियायोगः यदि अस्ति तस्मिन् समये तत्र तु संख्या अपि च द्रव्यस्य किमस्ति अन्यः संख्या क्रिया किं लिङ्गसंख्या अन्वयः। लिङ्गसंख्या अन्वयः नास्ति यत्र, तत्रैव निपातसंज्ञा प्राप्नोति। अत्र तु संख्या बुध्यते कुत्र प्र इति अस्ति, तत्र संख्या बुध्यते। आम् अतः तत्र निपातसंज्ञा न भवति इति भवती वदति किल एतावन्तं पर्यन्तम्। आमाम् इति मम अवगमनं सम्यक् अस्ति वा इति प्रष्टुम्। आमां, धातुना योगः अस्ति चेत् वचनस्य अन्वयः अस्ति इति कृत्वा तत्र निपातसंज्ञा भवति इति न वक्तुं शक्नुमः। इति कृत्वा कुत्र निपातसंज्ञा उपसर्गसंज्ञा गतिसंज्ञा एकत्र भवति इति प्रश्नः आसीत्। अस्तु अस्तु, अधुना स्पष्टमस्ति। अस्तु भगिनि, तत्र कथम् एकत्वसंख्या भवति भगिनि प्रायितस्य? प्र इत्यस्य एकत्वसंख्या कथं भवति? यत्र अव्ययम् इत्यस्य लक्षणं किम् अस्ति? यन्न वेत्ति खलु, यस्य परिवर्तनं न भवति। अव्ययं भवति चेत् निपातसंज्ञा अस्ति चेदेव अव्ययं भवति खलु। निपातसंज्ञा विना कथम् अव्ययं भवति? प्र इत्यस्य अव्ययसंज्ञा अस्ति इति केन उक्तम्? नास्ति तर्हि अव्ययं नास्ति इति कृत्वा एकत्वम् अस्ति इति वा? न, प्र इत्यस्य अव्ययसंज्ञा भवति न एकक्षणं प्रथमतया प्र इत्यस्य निपातसंज्ञा कथम् अस्ति इति प्रतिपादयतु, तदनन्तरं वचनस्य चिन्तनं कुर्मः। प्र इति निपातसंज्ञकः अस्ति वा न वा? अस्तु, निपातसंज्ञा कदा भवति? अद्रव्यवाची अस्ति चेत् निपातसंज्ञा भवति। गणे अस्ति चेत् गणे अपि भवतु भवेत्, तदनन्तरं अद्रव्यवाची अपि भवेत्। इदानीं पशु इति शब्दः विशेषणत्वेन एव प्रयुक्तः अस्ति खलु, क्रियाविशेषणत्वेन प्रयुक्तः। पशु वदति इत्यत्र प्राय क्रियाविशेषेण प्रयुक्तः अस्ति कृत्वा तत्र नपुंसकत्वम् एकत्वम् आगच्छति। इदानीं प्रा इति कथं नपुंसकत्वम् एकत्वम् इति वा? एकत्वं कुतः? नपुंसकलिङ्गे अस्ति,
अत्र क्रियाविशेषणानि अत्र एकत्वं नपुंसकत्वम् इति न नपुंसकत्वम् अस्ति, कर्मत्वं क्लीबत्वं न तु एकवचनत्वं। वचनत्वम् अस्ति इति कुत्र उच्यते? शनैः इति वयं वदामः चेत्, उच्चैः इति वयं वदामः चेत् तत्र वचनत्वम् अस्ति वा? तत्र अस्तु नपुंसकत्वम् अस्ति चेत् वचनत्वम् एकवचनत्वं वा बहुवचनत्वं वा किमपि भवेत् खलु। नपुंसकलिङ्ग अस्ति, इदानीं क्लीबत्वम् उक्तं चेत् कथं लिङ्ग एकवचनं द्विवचनं बहुवचनं न भवति? न, इदानीं लिङ्गान्वयः अस्ति इति वदति। अन्वयः अस्ति चेत् तत्र संख्यान्वयः अपि अस्ति इति वदति। परन्तु पशु इति शब्दस्य अत्र समीचीनं, परन्तु पशु इत्यस्य पशु वदति इति कृत्वा तत्र पशुशब्दस्य क्रियाविशेषणम् इत्युक्ते अन्यत्र तस्य प्रयोगः न शक्यते इति वदति वा? द्रष्टव्यं हि विशेषणरूपेण एव प्रायः एतादृशप्रयोगः भवति इति चिन्तयामि। नास्ति विशेष, यतोहि तत्र अत्र विशेष्यं भवेत् खलु, नो चेत् पशु इति शब्दः क्रियाविशेषणम् इति वदति। नो चेत् इदानीं पृथक्तया वदामश्चेत् केन सह सम्बन्धः? सुबन्तेन सम्बन्धः नास्ति, तत्र क्रियया सह सम्बन्धः अस्ति तस्य। इति चिन्तयामि चेत् तत्र नपुंसकलिङ्गे क्लीबत्वं चेत् तर्हि प्रायः एकत्वसंज्ञा स्यात्। इदानीं प्रा इत्यत्र कथं विशेषणत्वेन प्रयुक्तः अस्ति वा इति मम सन्देहः। विशेषणत्वेन न प्रयुक्तः। विशेषणत्वेन न प्रयुक्तः। इदानीं शीघ्रं गच्छति, केवलं शीघ्रम् इति शब्दः तस्य लिङ्गान्वयः संख्यान्वयः नास्ति। इत्युक्ते वाक्ये तस्य यदा प्रयोगः भवति तदानीं क्रियाविशेषणत्वेन प्रयोगः अस्ति चेत् तत्र लिङ्गान्वयः संख्यान्वयः इति यथा भवान् वदति अस्ति। परन्तु केवलं शब्दः शीघ्रम् इति शब्दः शीघ्रम् इति शीघ्रशब्द, इदानीं शीघ्रः शब्दः विशेषणत्वेन अपि भवति। न श्रूयते। शीघ्रमिति शब्दः, शीघ्रशब्दः, हरि ओम्, वदतु। शीघ्रशब्दः त्रिषु लिङ्गेषु भवति, विशेषणत्वेन भवति। इदानीं शीघ्रम् इति त्रिषु लिङ्गेषु कथं भवति? शीघ्रशब्दः त्रिषु लिङ्गेषु भवति। इदानीं अव्ययं नास्ति वा? शीघ्रं नास्ति, शीघ्र इति शब्दः अस्ति। अत्र कोशं दृष्ट्वा एव वदामि। जवोतशीघ्रं त्वरितं लघुक्षिप्रम् अरुन्धृतम् इति अमरकोशे अस्ति। तत् त्रिषु लिङ्गेषु भवति इति अस्ति। जवः, इदानीं जवः अश्वः, एवं शीघ्रः अश्वः, शीघ्रा नौका, एवमपि प्रयोगानि सन्ति। शीघ्रम् इति अव्ययमपि किञ्चित् अव्ययत्वेन प्रयोगः अस्ति वा न जानामि, यतोहि तत्र पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्गं भवति। तु केवलशीघ्रशब्दः प्रयुक्तः अस्ति चेत् नपुंसकलिङ्गे भवति। शीघ्रं तत्र नपुंसकलिङ्गम् अस्ति। केवलं किं केवलं शीघ्रम् इति वा? किम् उक्तवान्?
शीघ्रशब्द इदं केवलं शीघ्रं शीघ्रम् इति वदामश्चेत् तत्र नपुंसकलिङ्गत्वं नपुंसकलिङ्गत्वं तत्रैव क्रियाविशेषणत्वेन प्रयोगः तत्र अव्ययं न भवति वा तत्र अव्ययं नास्ति इति चिन्तयामि। क्रियाविशेषणानाम् अव्ययत्वं नास्ति इति वदति खलु आम् अव्ययत्वं अपेक्षते सर्वत्र नास्ति। तर्हि प्रादीनां निपातसंज्ञा कुत्र भवति इत्युक्ते भवान् वदति शीघ्रम् इति क्रियाविशेषणत्वेन तत्र निपातसंज्ञा नास्ति लिङ्गान्वयः वचनान्वयः संख्यान्वयः अस्ति सत्यं। तर्हि कुत्र प्रादीनां निपातसंज्ञा भवति इदानीं निपातसंज्ञा अद्रव्यवाची अस्ति चेत् निश्चयेन भवति इति भाति यतोहि पूर्वसूत्रमपि अस्ति तेन बाधकं नास्ति। अनन्तरं चादिवशत्वे प्रादयः उपसर्गाक्रियायोगे तन्त्रं गतिश्च इति अस्ति। इदानीं यदि निपातसंज्ञा अस्ति तर्हि मम अन्यः अपि सन्देहः अस्ति प्रा इति तत्र पदं नास्ति खलु प्रादिसमासे पदं नास्ति प्रा इति केवलं शब्दः एव न पदमस्ति पदमस्ति तस्य पदं नास्ति चेत् कथं समासः सुबन्तस्य सुबन्तेन सह समासः खलु तर्हि प्र इत्यस्य पदसंज्ञा तु अस्ति खलु प्रातिपदिकस्थले एव समासः किमपि सम्यक् न जानामि तदपि न अत्र तत् इदानीं प्र इत्यस्य तु पदसंज्ञा अस्ति खलु तदनन्तरं अव्ययाताप्सुपः इत्यनेन तर्हि तस्य सुब्लुक् कथं जातम् अव्ययाताप्सुपः तर्हि अव्ययसंज्ञा निपातसंज्ञा अस्ति चेदेव भवति खलु इति प्र इत्यस्य अव्ययसंज्ञा निपातसंज्ञा अस्ति अद्रव्यवाचिषु अर्थेषु तर्हि प्र इति अद्रव्यवाचिषु अर्थेषु एव प्रयोगः खलु प्र इत्यस्य प्रादेः तर्हि प्र इत्यस्य अव्ययसंज्ञा निपातसंज्ञा च अस्ति इदानीं तत्र क्रियायोगः अस्ति चेत् तदानीं तत्र गतिसंज्ञा उपसर्गसंज्ञा च भवति खलु किमस्ति अनिमा भगिनी किमपि वदति न अहं किमपि न उक्तवती भगिनि ओके केनचित् उक्तं वा भगिनी यावत्पर्यन्तं निपातसंज्ञा नास्ति तर्हि तत्र लुक् सुप् इत्यस्य लुक् कथं भवति न भवति न अव्ययादाप्सुपः इत्यनेन निपातसंज्ञा अस्ति चेत् यत् अव्ययं प्राप्नोति स्वरादिनिपात अव्ययम् इत्यनेन निपातसंज्ञा प्राप्नोति स्वरादिगणे अस्ति चेदपि अव्ययसंज्ञा भवति परन्तु प्रादयः स्वरादिगणे न सन्ति अतः निपातसंज्ञा काः चेत् एव अव्ययसंज्ञा सत्यं अतः तत्र निपातसंज्ञा यदा अस्ति तस्मात् अनन्तरमेव सुब्लुक् भवति किल अव्ययसंख्या यदा अस्ति तदनन्तरमेव सुब्लुक् भवति निपातसंज्ञा अस्ति अव्ययसंज्ञा अस्ति तदनन्तरं सुब्लुक् अस्ति अतः तत्र निपातसंज्ञा आवश्यकम् अस्ति इति भाति कुत्र प्रादीनां वा तदेव अहं चिन्तयन्ती अस्मि यदि तर्हि प्रादीनां निपातसंज्ञा अस्ति अनन्तरं गतिसंज्ञा उपसर्गसंज्ञा च भवति इति खलु आं भगिनि तदेव मम चिन्तने अस्ति अधुना न भगिनि तत्र गतिसंज्ञा अपि च निपातसंज्ञा भवति चेत् इदानीं प्रकृत्य इति भवति किल प्रायोगः कृतयोगः त्वा तर्हि पृथक् त्वातोसन् कसुनः अव्ययम् इति दातव्यम् इति नास्ति अत्र समग्रस्य अस्ति खलु समग्रस्य अस्ति तद्
इदानीमेव निपातसंज्ञा भवति चेत् स्वरादिनिपातमव्ययम् इत्यनेन अव्ययसंज्ञा तु प्राप्नोति, तर्हि पृथक् त्वात् सुन्खसुनः किमर्थम् आवश्यकम्? तत् समग्रस्य प्र इत्यस्य अव्ययसंज्ञा अस्ति, परन्तु प्रकृत्य इत्यस्य अव्ययसंज्ञा अस्ति केन सूत्रेण? अस्तु अस्तु, तत्तु भिन्नवार्ता खलु? आमाम् अवगतम्। अस्तु, अत्र अस्मिन् विषये किञ्चित् चिन्तनं कुर्मः इतोपि, परन्तु इदानीम् एतावता चर्चितं यत् इत्यस्य निपातसंज्ञा अव्ययसंज्ञा अस्ति चेदेव तस्य पदसंज्ञा अपि पदसंज्ञा तु सुप् इत्युक्ते प्रादिभ्यः सुप्रत्ययस्य विधानं भवति, तदनन्तरं सुप्रत्ययस्य लोपः भवति अव्ययात् आत्सुपः इत्यनेन। तर्हि प्रा इत्यस्य अव्ययसंज्ञा भवेत्, तदानीमेव सुप्रत्ययस्य लोपः भवति, यतोहि इदानीं सुप्रत्ययः न दृश्यते। तर्हि अव्ययसंज्ञा दातव्या चेत् तत्र निपातसंज्ञा अवश्यं भवेत्। तर्हि प्र इत्यस्य निपातसंज्ञा अस्ति, अव्ययसंज्ञा अपि अस्ति, सुब्लुक् जातः अथवा जातं, तर्हि प्र इति पदं लब्धं। केवलं प्र इत्यस्य निपातसंज्ञा अव्ययसंज्ञा अस्ति। इदानीं यदा धातुना सह योगः अस्ति तदानीं गतिसंज्ञा उपसर्गसंज्ञा च भवति। अस्तु, तर्हि इदानीं किञ्चित् अग्रे पश्यामः। किम् उषा भगिनी अग्रे पठति वा? अस्तु भगिनि। प्रादयः उपसर्गाः क्रियायोगे तत् अभवत्। प्रादयः उपसर्गाः क्रियायोगे गतिश्च इति एतानि त्रीणि सूत्राणि आकडारात् एका संज्ञा इति सूत्रस्य परिधौ एव सन्ति इत्यतः एकस्य रूपस्य एका एव संज्ञा अर्हा इति चिन्तयामः। परन्तु गतिश्च इति सूत्रे चकारग्रहणेन तिसॄणां संज्ञानां समावेशः सम्भवति। गतिश्च इति सूत्रे चकारः स्वीकृतः अस्ति, सः एव ज्ञापयति यत् अनेकसंज्ञानां समावेशः सम्भवति इति। अतः एव एकस्य रूपस्य उपसर्गसंज्ञा गतिसंज्ञा निपातसंज्ञा च भवितुम् अर्हति। ओके, इदानीमेव वयं चर्चितवन्तः। प्रादयः उपसर्गाः क्रियायोगे गतिश्च इति एतानि त्रीणि सूत्राणि प्रादय उपसर्गाः क्रियायोगे गतिश्च इत्यनेन उपसर्गसंज्ञा अपि च गतिसंज्ञा अस्ति। एतानि त्रीणि सूत्राणि अपि आकडारात् एका संज्ञा अधिकारे अस्ति इत्यनेन प्रादयः उपसर्गसंज्ञा गतिसंज्ञा अपि च निपातसंज्ञा अव्ययसंज्ञा अपि वयम् इदानीं दृष्टवन्तः। त्रीणि गतिश्च इति सूत्रेण तिसॄणां संज्ञानां समावेशः सम्भवति। प्रादयः उपसर्गा गति इति त्रीणि संज्ञा सम्भवति, परन्तु क्रियायोगः अस्ति चेत् उपसर्गा गतिसंज्ञा, क्रियायोगः नास्ति चेत् प्रादयः कृते अद्रव्यवाचिषु अर्थे निपातसंज्ञा अस्ति, अव्ययसंज्ञा अस्ति, परन्तु क्रियायोगः नास्ति इत्यनेन उपसर्गसंज्ञा गतिसंज्ञा च न तिष्ठति इति खलु भगिनि? पुनः वदतु तत् यदुक्तं पुनः। ओके, प्रादयः उपसर्गाः क्रियायोगे गतिश्च इति त्रीणि सूत्राणि इत्यनेन प्रादेः
प्रादिगणे ये शब्दाः सन्ति तत् क्रियायोगम् अस्ति चेत् उपसर्गसंज्ञा अपि च गतिसंज्ञा अपि भवति। तदानीं वयं वदामः प्रादिसंज्ञा क्रिया उपसर्गसंज्ञा गतिसंज्ञा त्रीणि संज्ञानां तिसृणां संज्ञानां समावेशः सम्भवति इति। परन्तु क्रियायोगः नास्ति चेत् प्र इति प्रादिशब्दाः प्रादिगणे ये शब्दाः सन्ति तत् तेषाम् अद्रव्यवाचिषु अर्थे निपातसंज्ञा अव्ययसंज्ञा तिष्ठति एव। निपातसंज्ञा अस्ति इत्यनेन अव्ययसंज्ञा अपि सम्भवति। अद्रव्यवाचिषु अर्थे प्रादिगणशब्दाः अव्ययसंज्ञा अपि भवति इति। यदा गतिश्च इति सूत्राद् अग्रे पठामि वा भगिनि? भगिनी अन्तिम वाक्य अस्मिन् परिच्छेदे इति साधु अस्ति वा दोषाय अस्ति? गतिश्च तत् वाक्यं वदति भगिनि? गतिश्च इति सूत्रे एकवारं पठतु तदनन्तरं पश्यामः किं वाक्यम् अन्तिम परिच्छेदे अन्तिमवाक्यं। अत एव एकस्य रूपस्य उपसर्गसंज्ञा गतिसंज्ञा निपातसंज्ञा च भवितुम् अर्हति। आं भवितुमर्हति यतोहि प्र इत्यस्य इत्यत्र अव्ययताप्सुपः इत्यस्य कार्यं भवेत् खलु तदानीमेव तत्र प्र इति लभ्यते। नो चेत् तत्र किं विसर्गः किमपि दृश्येत खलु प्रः इति भवेत्। सुप्रत्ययस्य विधानं यदा भवति तर्हि प्रः इति भवेत् परन्तु प्रः इति न श्रूयते प्र इति श्रूयते तर्हि सुप्रत्ययस्य लोपः जातः। केन सूत्रेण लोपः जातः इति चेत् अव्ययादाप्सुपः इत्यनेन एव लुप्तः। अव्ययादाप्सुपः इत्यनेन लुप्तः चेत् तर्हि तस्य निपातसंज्ञा भवेत् नो चेत् कथं लोपः। अतः प्र इति केवलं प्र इति एव पश्यामः चेत् तत्र अव्ययसंज्ञा अस्ति निपातसंज्ञा अस्ति अद्रव्यवाचिषु अर्थेषु। निपातसंज्ञा अस्ति निपातसंज्ञा अस्ति चेत् अपि उपसर्गसंज्ञा गतिसंज्ञा अपि अस्ति इति न तद् अनन्तरं प्रथमतया केवलं प्र इति अस्ति चेत् तत्र निपातसंज्ञा अस्ति अव्ययसंज्ञा अस्ति खलु। अस्ति आं भगिनि तत् अवगतं। परन्तु उपसर्गसंज्ञा गतिसंज्ञा तु धातुना क्रियायोगः धातुना योगे क्रियायोगे अस्ति चेत् एव उपसर्गसंज्ञा गतिसंज्ञा। परन्तु अतः एव एकस्य रूपस्य उपसर्गसंज्ञा गतिसंज्ञा निपातसंज्ञा च भवितुम् अर्हति इति चेत् उपसर्गसंज्ञा गतिसंज्ञा अस्ति चेत् अपि निपातसंज्ञा अस्ति इति वा? आमां प्र इत्यस्य प्रकृत्य इत्यत्र प्र इत्यस्य निपातसंज्ञा अस्ति आदौ एव निपातसंज्ञा अस्ति। कृ धातुना योगे तत्र उपसर्गसंज्ञा गतिसंज्ञा च प्राप्ता। तर्हि गतिश्च इति चकारग्रहणेन यद्यपि एतानि सर्वाणि सूत्राणि आकडारात् एका संज्ञा इति क्षेत्रे सन्ति तथापि चकारग्रहणेन तत्र एतासां सर्वासाम् अपि संज्ञानां समावेशः भवितुमर्हति चकारग्रहणेन। अस्तु यद्यपि आकडारात् एका संज्ञा अस्ति इत्यपि परसंज्ञा इत्येव ग्रहणम् इति नास्ति। ओके गतिश्च च ग्रहणेन निपातसंज्ञा अपि भवितुम् अर्हति इति। अस्तु गतिश्च इत्यस्य च इति अहं चिन्तितवती उपसर्गाः क्रियायोगे गतिश्च इति अस्ति इत्यस्य कृते उपसर्गसंज्ञा एव अस्ति चेत् एव गतिसंज्ञा अस्ति इति। परन्तु गतिश्च इत्यनेन च इत्यनेन प्रादयः अपि च निपातसंज्ञा अपि भवति इति। प्रादीनां निपातसंज्ञा अपि अस्ति क्रियायोगे गतिसंज्ञा उपसर्गसंज्ञा च भवति संज्ञासमावेशार्थं चकारग्रहणम्। अस्तु अस्तु भगिनि संज्ञा समावेशार्थम्। अस्तु
अग्रे एकं वाक्यम् ओके इदानीम् अन्य कोऽपि पठतु अन्य कोऽपि पठतु भगिनि समयः अस्तु अस्तु तर्हि किम् अरुणा भगिनी पठति वा आं भगिनि पठामि गतिसंज्ञा कर्तुम् अन्यानि 19 सूत्राणि न न अन्तिमवाक्यं पूर्वस्मिन् परिचये यदा गतिश्च इति सूत्र आधारेण 20 प्रादीनां गतिसंज्ञा जायते तदा तेषां कृदन्तप्रातिपदिकेन सह यः गतिसमासः भवति तस्य व्याख्यानं एतावता कृतम् इतः अग्रे 19 सूत्राणि सन्ति यैः गतिसंज्ञा गतिसमासः च भवति गतिश्च सूत्रे आधारेण एव 20 प्रादीनां गतिसंज्ञा भवति जायते वयं जानीमः गतिसंज्ञा पदं कृदन्तप्रातिपदिकेन सह एव समासः भवति गतिसमासः भवति अत्रार्थम् अग्रे 19 सूत्राणि सन्ति तैः गतिसंज्ञा गतिसमासः च भवति गतिसंज्ञा आधारे प्रादीनां गतिश्च सूत्रेण 20 प्रादयः गतिसंज्ञा जायते समासः गति कृदन्तेन प्रातिपदिकेन एव समासः भवति भगिनि अत्र 19 सूत्राणि अपि सन्ति गतिसंज्ञा गतिसमासः एकक्षणं बहु समीचीनं तत्र तर्हि अत्र सारांशः कः इति चेत् यत्र प्रादिः अस्ति चेत् तत्र तिस्रः अपि संज्ञाः भवितुमर्हन्ति उपसर्गसंज्ञा गतिसंज्ञा निपातसंज्ञा सकारग्रहणेन संज्ञायाः समावेशः इति एव अत्र सारांशः कोऽपि संशयः अस्ति वा तत्र ओके अस्तु अग्रे गच्छतु पठामि भगिनि गतिसंज्ञा आमाम् अग्रे गच्छतु गतिसंज्ञां कर्तुम् अन्यानि 19 सूत्राणि गतिसंज्ञां कर्तुम् अन्यानि यानि 19 सूत्राणि सन्ति तैः यदा गतिसंज्ञा जायते तदा तेषां कृदन्तप्रातिपदिकेन सह यः गतिसमासः भवति तस्य व्याख्यानं करिष्यते ध्येयं यत् एतैः 19 सूत्रैः केवलं गतिसंज्ञा एव जायते एतेषां गतिसंज्ञकानां गतिसमासः तु कुगतिप्रादयः इति सूत्रेण एव जायते अत्र अत्रैव पूर्वपरिच्छेदे किम् उक्तं तदेव अस्ति गतिसंज्ञा कर्तुं 19 सूत्राणि सन्ति ते गतिसंज्ञा जायते तदनन्तरं तद् कृदन्तप्रातिपदिकेन गतिसमासः कर्तुं शक्यते परन्तु 19 सूत्रैः केवलं गतिसंज्ञा एव सूच्यते एव प्रदर्श्यते गतिसंज्ञा तदनन्तरं केन सूत्रेण गतिसमासः भवति इति चेत् कुगतिप्रादिः सूत्रेण एव गतिसंज्ञा भवति न गतिश्च इति सूत्रेण गतिसंज्ञा भवति कुगतिप्रादयः इत्यनेन समासः भवति कुगतिप्रादयः समासः भवति समीचीनं तर्हि गतिसंज्ञां प्राप्तुम् एकं सूत्रम् अस्ति गतिश्च इति सूत्रं परन्तु अन्यानि अपि सूत्राणि सन्ति यैः गतिसंज्ञा जायते तर्हि कुगतिप्रादयः इत्यनेन गतिसमासः
इति गतिसमासं प्राप्तुम् इतोपि 19 सूत्राणि सन्ति गतिसंज्ञां प्राप्तुं 19 सूत्राणि गतिसंज्ञा प्राप्तुं 19 सूत्राणि अस्ति गतिश्च इति सूत्रमपि अस्ति आमां गतिश्च इति सूत्रमपि अस्ति इतोपि सूत्राणि अपि सन्ति तत्र आदौ अस्ति ऊर्यादि च्वी दाचश्च इति सूत्रं किं श्रीराममहोदय पठितुम् इच्छति वा धन्यवादः श्रीराममहोदय पठितुम् इच्छति वा केवलं शृणोति वा हरि ओम् किम् अद्य न पठितुं शक्नोमि ओके ओके तर्हि किं शोभा भगिनी पठतु आं भगिनि ऊर्यादि च्वीडाचश्च इति सूत्रम् ऊर्यादि च्वीडाचश्च ऊर्यादयः च्वीप्रत्ययान्तशब्दाः डाच् प्रत्ययान्तशब्दाः च क्रियायोगे गतिसंज्ञकाः भवन्ति ऊर्यादिगणे ये शब्दाः पाठिताः च्वीप्रत्ययान्तशब्दाः डाच् प्रत्ययान्तशब्दाः च क्रियायोगे गतिसंज्ञकाः भवन्ति अस्तु तदेव इदं सूत्रं संज्ञासूत्रं वर्तते च्वीप्रत्ययः तथा डाच् प्रत्ययः क्रू भू अस् इत्येतैः धातुभिः योगे एव विधीयते अतः अस्मिन् सूत्रे च्वीप्रत्ययः तथा डाच् प्रत्ययः इत्यनयोः साहचर्यात् ऊर्यादीनाम् अपि गतिसंज्ञा क्रू भू अस् इत्येतैः धातुभिः योगे एव भवति अन्यधातुभिः योगे न भवति इति अवगन्तव्यम् ऊरी आदिः येषां ते ऊर्यादयः च्वीश्च डाच् च तेषाम् इतरेतरद्वन्द्वः ऊर्यादिच्विडाचः ऊर्यादिच्विडाचः प्रथमान्तं च अव्ययपदं द्विपदमितं सूत्रं प्रागीश्वरात् निपाताः इत्यस्मात् सूत्रात् आरभ्य अधिरीश्वरे इति सूत्रपर्यन्तं निपाताः इत्यस्य अधिकारः अस्ति अतः अस्मिन् अधिकारे ये शब्दाः पाठिताः तेषां निपातसंज्ञा अपि भवति निपातसंज्ञा भवति इति कारणेन तेषां शब्दानाम् अव्ययसंज्ञा अपि भवति अव्ययसंज्ञा भवति इति कारणेन सुपः लुक् भवति अव्ययात् आप्सुपः इत्यनेन सूत्रेण गतिसंज्ञा च भवति इति कारणेन तेषाम् असुबन्तेन क्षम्यतां गतिसंज्ञा च भवति इति कारणेन तेषाम् असुबन्तेन सह नित्यसमासः भवति येषां गतिसंज्ञा अस्ति तेषां योगे एव अयं नित्यसमासः भवति अस्मिन् सूत्रे उक्तानां शब्दानां गतिसंज्ञा क्रू भू अस् इत्येतैः धातुभिः योगे एव भवति अतः गतिसमासः अपि तैः योगे एव भवति अस्मिन् सूत्रे उपसर्गाः क्रियायोगे इत्यस्मात् सूत्रात् क्रियायोगे इत्यस्य अनुवृत्तिः गतिश्च इत्यस्मात् सूत्रात् गतिः इति पदस्य वचनपरिणामं कृत्वा गतयः इति पदस्य अनुवृत्तिसहितसूत्रम् ऊर्यादि च्वीडाचश्च क्रियायोगे गतयः इति अस्तु इदानीं गतिसंज्ञा इति शीर्षिकायां गतिसंज्ञां कर्तुम् अन्यानि 19 सूत्राणि इति पूर्वम् उक्तं तत्र एकं सूत्रम् ऊर्यादि च्वीडाचश्च इति ऊर्यादिगणे सन्ति एते अतः ऊर्यादयः इति तत्र च्वी प्रत्ययान्त अपि च डाच् प्रत्ययान्तशब्दानां किं विषयः इदानीं ते क्रियायोगे गतिसंज्ञकाः भवन्ति इति अपि च इदं संज्ञासूत्रम् अस्ति अपि च तत्र मुख्यविषयः च्वी प्रत्ययः डाच् प्रत्ययः केवलं क्रू भू अस् इत्येतैः धातुभिः एव विधीयते न तु अन्येषां धातूनां योगे अपि च
कथं जानीमः तत् कथं जानीमः इति चेत् स्त्रीप्रत्ययस्य विधानार्थं यद् सूत्रं तत्र तेन सूत्रेण उच्यते स्त्रीप्रत्ययः कृबु अस्ति इत्येतैः योगे एव विधीयते इति एवं डाच् प्रत्ययस्य विधायकसूत्रं यदस्ति तत्र उच्यते इति वयम् अवगन्तुं शक्नुमः। आम् आम् अग्रे तत् दृष्टवन्तः। तर्हि तदनन्तरं तत्र अस्मिन् सूत्रे च्वी प्रत्ययः डाच् प्रत्ययः इत्यनयोः साहचर्यात् ऊर्यादीनाम् अपि गतिसंज्ञा भवति। तर्हि तत्र यदा किन्तु केवलं क्रूभू अस्ति धातूनां योगे गतिसंज्ञा अपि भवति। अपि च ऊर्यादि डाच् तत्र प्रागेश्वरात् निपाताः इति इत्यस्मात् सूत्रात् आरभ्य अधिरीश्वरे इति इदानीं पूर्वं दृष्टवन्तः। सूत्रपर्यन्तं निपाताः इत्यस्य अधिकारः प्रवर्तते। अतः एतेषां निपातसंज्ञा अपि भवति। निपातसंज्ञा यदा भवति तदा अव्ययसंज्ञा अपि भवति इति अपि चर्चितवन्तः। तर्हि एतेषां निपातसंज्ञा इदानीं निपातसंज्ञा अस्ति, अव्ययसंज्ञा अपि अस्ति। अव्ययसंज्ञा भवति चेत् सुपः लुक् भवति, अव्ययात् आप्सुपः इति अपि दृष्टं। तर्हि सुप् विधीयते, तदनन्तरं तस्य लुक् भवति अव्ययात् आप्सुपः इति, यतोहि निपातसंज्ञा अस्ति, अव्ययसंज्ञा अपि अस्ति। गतिसंज्ञा भवति यतोहि क्रियायोगे धातोः योगे भवति इत्यनेन क्रियायोगः भवति तत्र, इति कारणेन तत्र गतिसंज्ञा अपि भवति। तर्हि तेषाम् असुबन्तेन सह नित्यसमासः भवति। इदानीं तत्र गतिसंज्ञा अस्ति इत्यनेन सुबन्तेन सह समासः न भवति, असुबन्तेन सह एव समासः, इत्युक्ते धातोः सह एव समासः भवति। समासे धातुः दृश्यते प्रक्रियायां। येषां गतिसंज्ञा अस्ति तेषां योगे अयं नित्यसमासः भवति इति तत्र दृष्टवन्तः। अपि च अस्मिन् सूत्रे उक्तानां शब्दानां गतिसंज्ञा क्रूभू अस्ति इत्येतैः एव इति स्मरणीयम्, अन्यत्र न भवति इति। अपि च उपसर्गाः क्रियायोगे इत्यस्मात्, इदानीं तत्र अनुवृत्तिः उपसर्गाः क्रियायोगे इत्यस्मात् क्रियायोगे इत्यस्य अनुवृत्तिः स्वीकृतं। तत्र गतिश्च इत्यनेन तत्र किञ्चित् वचनपरिणामं कृत्वा गतयः इति स्वीकृतं, न तु गतिः इति। अतः तत्र अनुवृत्तिसहितसूत्रे अन्ते गतयः इति दृश्यते। तर्हि ऊर्यादि च्वी डाचश्च तयोः क्रियायोगे गतयः भवन्ति इति अनुवृत्तिसहितसूत्रं वदति। सम्यक् वा भगिनि? आमां सम्यक् अस्ति भगिनि, सम्यक्। क्षम्यताम्, अत्र शब्दः अस्ति। ओके, तर्हि अत्र सूत्रस्य विषये तत्र वंशभगिनी वदति वा पुनः सारांशरूपेण सूत्रार्थः? आं भगिनि, वदिष्यामि। ऊर्यादि च्विडाचश्च इति सूत्रमस्ति। ऊर्यादयः इति एकः गणः अस्ति, ऊर्यादिगणः अस्ति। च्वी प्रत्ययान्तशब्दाः ये सन्ति, ये शब्दाः च्वी प्रत्ययान्तेन विहितः अस्ति, अपि च डाच् प्रत्ययान्तशब्दाः ये सन्ति ते क्रियायोगे गतिसंज्ञकाः भवन्ति इति उक्तं सूत्रार्थः अस्ति। अतः तत्र ऊर्यादिगणे केचन शब्दाः सन्ति, अपि च च्वी प्रत्ययान्तशब्दः सन्ति। एतत्तु संज्ञा अस्ति, तत्र गतिसंज्ञा प्राप्नोति, एतत्तु संज्ञासूत्रमस्ति। अपि च च्वी प्रत्ययान्तः शब्दः इत्युक्ते तत्र कथं कृ भू
एतैः धातुभिः सह एव तत्र डाच् च्वी प्रत्ययस्य विधानं भवति अपि च डाच् प्रत्ययस्य विधानमपि एतैः धातुभिः सह विद्यते अपि च अस्मिन् सूत्रे अस्मिन् सूत्रे च्वी प्रत्यय डाच् प्रत्ययोः साहचर्यात् तुर्यादिगणे गतिसंज्ञा ओके अस्तु तत्र च्वी प्रत्ययान्तः शब्दः अपि च डाच् प्रत्ययान्तः शब्दः तत्र गतिसंज्ञा प्राप्नोति अपि च अतः तेन कारणेन साहचर्यात् ऊर्यादिगणे ये शब्दाः सन्ति ते अपि गतिसंज्ञा प्राप्नुवन्ति इति साहचर्यात् इति अपि उक्तम् तत्र सूत्रस्य विवरणं किमस्ति इत्युक्ते तत्र ऊर्यादयः च्वीश्च डाश्च एतेषाम् इतरेतरद्वन्द्वसमासः अस्ति अपि च प्रागीश्वरानिपाताः इति एकः अधिकारसूत्रम् अस्ति अस्मिन् सूत्रे तत्र प्रा आदिशब्दाः तत्र प्रादयः ये सन्ति ते निपातसंज्ञा प्राप्नुवन्ति प्रागीश्वरनिपाताः इति सूत्रे तत्र अधीरीश्वर इति सूत्रपर्यन्तम् एतत् अधिकारः प्रचलति एषः अधिकारः प्रचलति इति कारणेन तत्र प्रा आदिशब्दाः निपातसंज्ञा प्राप्नुवन्ति निपातसंज्ञायाः कारणेन तत्र स्वरादिनिपातम् अव्ययम् इति सूत्रेण ते एतेषाम् अपि तत्र अव्ययसंज्ञा भवति अव्ययसंज्ञा भवति इति आवश्यकमस्ति यतोहि अव्ययात् आप्सुपः इत्यनेन सुब् लुक् न भवति यदि एतेषाम् एते अपि तत्र सुबन्ताः एव सन्ति प्रा आदि सुबन्ताः सन्ति यदि तत्र समासः भवति तत्र सुप् विधानमपि भवति यदि सुप् विधानं भवति तर्हि तत्र सुप् इत्यस्य लोपः आवश्यकः अस्ति यदा समासः भवति अतः तेषाम् यदि निपातसंज्ञा नास्ति तर्हि अव्ययादाप्सुपः इति सूत्रेण तत्र कार्यं न भवति इति कारणात् तेषां निपातसंज्ञा अपि भवति क्रियायोगे गतिसंज्ञा अपि भवति अपि च तत्र उपसर्गसंज्ञा अपि भवति अतः त्रयः तिस्रः संज्ञाः भवन्ति प्रादीनां प्रागीश्वरनिपाताः इति यत् अस्ति एते प्रादयः सन्ति इति एव अस्ति इति चिन्तयामि भगिनी अस्मिन् परिच्छेदे अन्यत् किमपि अस्ति वा न तावदेव केवलं संज्ञायाः विधानं संज्ञायाः विधानं केवलम् अनेन सूत्रेण कृबु अस्ति गतिश्च इति सूत्रेण यत् प्रादयः गतिसंज्ञा प्राप्नोति अन्यैः सूत्रैः अपि तत्र गतिसंज्ञा प्राप्तुम् अर्हन्ति नवदशैः सूत्रैः इति उक्तम् अतः गतिसंज्ञा बहुत्र भवति इति अवगन्तव्यम् समीचीनं सम्यक् अस्तु तर्हि अहं चिन्तयामि अत्र स्थगनं कुर्मः इतः अग्रे सर्तुं शक्नुमः मम एकः सन्देहः अस्ति द्रष्टुम् आरोम्य वदतु भगिनि इदानीं स्वी प्रत्यान्तशब्दः अस्ति उदाहरणमस्ति प्रायः शुक्लीकृत्य अस्ति खलु अशुक्लं शुक्लं करोति इति शुक्लीकरोति इति खलु उदाहरणम् अग्रे आयास्यति सूत्रम् आयास्यति सूत्रं पठामः अग्रे अस्तु विकल्पेन भवति वा विकल्पेन समासः वा नित्यत्वेन समासः भगिनि गतिसमासः इति वा यत्र स्वीप्रत्यान्तशब्दः विधीयते तत्र तु नित्यसमासः शुक्लीकृत्य इति नित्यसमासः तर्हि शुक्ली अनन्तरं करोति इति न वक्तुं शक्नुमः न करोति इति तु तिङन्तमस्ति खलु अतः शुक्लीकरोति इति वक्तुं शक्यते तत्र क्लेशः नास्ति तत्र समासः नास्ति अस्तु तत्र नास्ति नास्ति कृतन्तेन सह एव भवतु अस्तु समासः शुक्लीकृत्य इति तु समासः तत्र गतिसमासः नित्यसमासः अस्तु अवगच्छामि शुक्लीकरोति इत्यत्र समासः नास्ति समस्या नास्ति अस्तु अनुगच्छामि धन्यवादः अस्तु तर्हि भगिनी तत्र शुक्लीकृत्य इत्यस्य निपातसंज्ञा अपि भवति वा
शुक्लीकृत्य इत्यत्र काः संज्ञाः भवन्ति इति चिन्तनम् अग्रे कुर्मः। शुक्ली इति पदस्य अव्ययसंज्ञा भवति। शुक्ली इति पदस्य अव्ययसंज्ञा भवति, गतिसंज्ञा भवति। द्विप्रत्ययान्तशब्दः अभवत् खलु, इदं तु द्विप्रत्ययान्तशब्दः, तर्हि द्विप्रत्ययान्तशब्दाः 1461 इति अस्ति, तत्तु प्राग्रीश्वरान् निपाताः इत्यस्मात् आरभ्य अधिरीश्वरे इति पर्यन्तं निपाताः इत्यस्मिन् अस्ति। तर्हि शुक्लीकृत्य इति निपातम् इति वक्तुं शक्यते वा इति? न, शुक्ली इति एव निपातः। श्रीप्रत्ययान्तः तु केवलं शुक्ली। शुक्ली इति पदमेव श्रीप्रत्ययान्तः, तस्य निपातसंज्ञा अव्ययसंज्ञा सर्वं भवति। तर्हि तादृशशुक्ली इति श्रीप्रत्ययान्तस्य कृधातुना योगः यदा भवति तदानीं गतिसंज्ञा अपि भवति। शुक्ली इत्यस्य गतिसंज्ञा अपि भवति। गतिसंज्ञा भवति चेत् शुक्लीयोगः कृत्य गतिसमासः भवति। अव्ययसंज्ञा भवति इति तु स्पष्टमस्ति, परन्तु निपातसंज्ञा अपि भवति इति मनसि न आयाति। तत्र शुक्ली तत्र प्रागीश्वरान् निपातः इत्यस्य अधिकारे अस्ति ऊर्यादिच्वीडाचश्च इति सूत्रम्। अतः तत्र निपातसंज्ञा अपि भवति, अव्ययसंज्ञा अपि भवति। अनन्तरं समग्रस्य अपि अव्ययसंज्ञा भवति। शुक्लीकृत्य इति समग्रस्य अव्ययसंज्ञा। तत्सर्वम् अग्रे पश्यामः। अस्तु, विस्तृतया चर्चा अस्ति, किमर्थम् एतत् सर्वं तत् पश्यामः, क्रमेण गच्छामः। वस्तुतः पूर्वम् एकवारं दृष्टमासीत्, इदानीं द्वितीयवारं पश्यामः। अस्तु, अत्र स्थगनं कुर्मः भगिनी। विशिष्टः ऊहः व्यूहः इति प्रादिसमासः अस्ति किल? विशिष्टः व्यूहः इति विशिष्टः व्यूहः इति प्रादिसमासः अस्ति वा इति प्रश्नः। वि प्लस् ऊह, वि इत्युक्ते विशिष्टः इति खलु? आम्, प्रादिसमासः खलु। आम्, यथा विरुद्धः पक्षः विपक्षः। आमामाम्। अकृतव्यूहः पाणिनीयः तत्र अस्ति किल? अतः कथं तत्र अकृतव्यूहः पाणिनीयः, तत्र व्यूहः इति अस्ति, निश्चयः इति अस्ति किल व्यूहः इत्यस्य अर्थः। तत्र विशिष्टः ऊहः इति अर्थं प्राप्नोति। अतः कः समासः? मया न बुद्धम्। अकृतव्यूहः पाणिनीयः इत्यस्य कः सम्बन्धः इति न बुद्धं। तत्र व्यूहः इति शब्दः अस्ति। व्यूहः इति पदं निष्पन्नं। तत्र व्यूहः इत्युक्ते विशिष्टः ऊहः व्यूहः, निश्चयः इति कोशे अस्ति। अतः कः समासः भवितुमर्हति इति चिन्तनम् आसीत्। प्रादिसमासः इति उक्तवती खलु भवती? आमाम्, तदेव। परन्तु अकृतव्यूहः पाणिनीयः इत्यस्य कः सम्बन्धः इति न भूतं। न, सः शब्दः अस्ति तदेव। सः शब्दः अस्ति तेन न तत् कथम् अस्ति प्रायः केवलं समासं पृच्छन्ति अस्ति भगिनी, तावदेव भगिनी। न तु अकृतव्यूहः पाणिनीयः खलु। तस्य सम्बन्धः नास्ति, तत्र पदं प्राप्तम्। ओके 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 ओके, या कति प्रादिसमासः तु अस्ति एव। आमां, नास्ति, क्लेशः नास्ति तत्। धन्यवादः। ओके, अस्तु, धन्यवादः, नमस्कारः। धन्यवादः भगिनी। धन्यवादः भगिनी, नमस्कारः। धन्यवादः, नमस्कारः। धन्यवादः, नमस्कारः। नमस्कारः भगिनी।